जानाति इत्यत्र आवरणभङ्गः फलं भवति इत्युक्तम्। आवरणभङ्गरूपफलस्य आश्रयः कर्म। अतः घटं जानामि इति ज्ञाने घटस्य कर्मत्वं भवति। अज्ञानरूप आवरणभङ्ग आश्रयत्वात्। इदानीं संशयः भवति, अतीतघटः अनागतघटः अर्थात् इदानीं घटः नास्ति, पश्चात् काले घटः भविष्यति। तादृशघटम् अहं जानामि अथवा देवदत्तः जानाति इति प्रयोगः कथं भवितुमर्हति? तत्र वस्तु घटः वस्तुतः नास्ति। एवं तर्हि आवरणभङ्गस्य आशयः कथं भवितुमर्हति? अविद्यमानं वस्तु फलस्य आशयः कथं भवितुमर्हति? आवरणभङ्गः इत्युक्ते लोके किञ्चित् आभरणमस्ति तर्हि तस्य भङ्गः कर्तुं शक्यते। इदानीम् अस्माभिः अज्ञानरूपम् अदृश्यम् आवरणं कल्प्यते। तदावरणं घटस्य विषये अस्ति। तादृश आवरणस्य भङ्गः ज्ञानेन भवति। एवं तादृशज्ञानभङ्गस्य आश्रयः घटः इति वदामः। अतीतः घटः कथम् एवं अज्ञानावरणभङ्गस्य आश्रयः भवति इति सन्देहः। एवम् अनागतस्य भविष्यत्काले जनिष्यते यः घटः सः कथम् आवरणभङ्गस्य आश्रयः भवति? आगामिकालिकं घटं जानामि इति कथं प्रयोक्तुं शक्यते? अतः तत्र प्रश्नः अस्ति। तत्र नैयायिकाः वदन्ति यदि तत्र ज्ञानं भवति तर्हि विषयतया ज्ञानाश्रयः अतीतघटः तद्वत् आगामिघटः अपि ज्ञानस्य विषयतया ज्ञानाश्रयः भवति इति तत्र समासानन्ते वदन्ति। यतः अनुभवबलात् यदि आवरणभङ्गस्य तत्र फलत्वेन प्रतीतिर्नास्ति तर्हि इदानीमपि अतीतं घटं वयं जानीमः। तदानीम् इदानीं नूतनज्ञाने पूर्ववत् ज्ञानं न भवति। अतः यथा पूर्वं न जानामि इति प्रतीतिः भवेत् इत्यपि सन्देहः अस्ति। तत्र नैयायिकानां यथा विषयतया ज्ञानाश्रयत्वं भवति तद्वदेव अस्माभिरपि स्वीकर्तुं शक्यते अनुभवबलात्। पुनः अपरः अपि मार्गः अस्ति। कः सः? सत्कार्यवादः अस्ति। यद्यत् कार्यं भवति तद् उत्पत्तेः पूर्वमपि अस्ति। अर्थात् कारणे कार्यं वर्तते उपसंहृतक्रमरूपेण। तत्र कार्यमपि अस्ति, परन्तु उत्पत्तिक्षणे तादृशघटः सूक्ष्मरूपेण वर्तमानः घटः
उत्पत्त्या प्रकाशितः भवति इत्येव सर्वदा कार्यं वर्तते। विद्यमानः एव घटः इदानीम् उत्पत्त्या प्रकाशते इत्येव। तद्वत् नष्टः घटः इति वयं वदामः। एवञ्च नाशः कीदृशः? नाशः तस्यैव कारणे उपादानकारणे लयः, अस्पष्टतया स्थितिः, एवञ्च तत्र उपसंह्रियते कारणे। तादृशरीत्या वयं पश्यामः तर्हि अतीतः घटः अपि वर्तते, आगामि घटः अपि वर्तते, विद्यमानघटः अपि वर्तते। म्हणजे भूतघटः कारणे वर्तते, आगामि घटः अपि कारणे वर्तते। एवं भवति इत्यतः तत्र प्रमाणं किम् अस्ति इत्युक्ते सत्कार्यवादः। तदेवेदम् अग्र आसीत्। पूर्वम् इदानीं विविधरीत्या दृश्यमानं यद् जगदस्ति तज्जगत् उत्पत्तेः तत्र प्रकाशप्राप्तेः पूर्वमपि आसीत्, एवञ्च सर्वमपि सत् एव आसीत्। तद्वदेव वयमपि स्वीकुर्मः। एवञ्च वाक्यपदीये उच्यते उक्तञ्च तिरोभावाभ्युपगमे भावानां सैव नास्तिता। ब्रह्मणः अस्तित्वं भवति, ब्रह्मैव पश्चात् नानारूपेण विवर्तते। एवं ब्रह्मणः सत्तारूपेण सत्ता अस्ति, सा सत्ता एव सर्वत्र वर्तते। एवञ्च भावानां नाशः कः इत्युक्ते तिरोभावस्य स्वीकारे सति। तिरोभावः अप्रत्यक्षत्वप्राप्तिः स्वीक्रियते तर्हि सा एव भवति। तादृश सत्ता एव ब्रह्मसत्ता एव वस्तुतः अत्र नास्तिता भवति, नाशः भवति। एवञ्च तिरोभावे सति तिरोभावप्राप्ता सत्ता, एवञ्च तिरोभावप्राप्तिरेव सत्तायाः नाशः। वस्तुतः वस्तुनः नाशो नास्ति। भावानां तिरोभावाभ्युपगमे सा एव सत्ता एव नास्तिता, नास्ति इति भावः नाशः। लब्धक्रमे तिरोभावे नश्यतीति प्रतीयते। लब्धक्रमे तिरोभावे, तिरोभावः क्रमं प्राप्नोति तर्हि साध्यरूपेण, तर्हि तदानीं नश्यति इति प्रतीतिः। एवञ्च साधनसंसर्गेण साधकसाधनसम्पर्केण वस्तुनः तिरोभावस्य क्रमः सम्बध्यते तर्हि तदानीं वयं वदामः नश्यति। इदानीं घटः विद्यमानः अस्ति, घटस्य दण्डादिनिपातेन क्रमिकः तिरोभावः भवति। एवञ्च तादृशतिरोभावः एव नाशः। वस्तुतः घटस्य नाशः नास्ति, यतः घटः मृद्रूपेण पश्चादपि वर्तते। तद्वत् तादृशस्य घटस्य विद्यमानत्वात् घटः अतीतः घटः
तद्वत् अनागतः घटः अपि आवरणभङ्गरूपफलस्य आश्रयः भवति। तादृशफलाश्रयत्वात् कर्म अपि भवति। एवम् अतीतघटः अपि फलाश्रयत्वेन कर्म, आगामिघटः अपि फलाश्रयत्वेन कर्म। एवं प्रतिपाद्य इदानीं कर्मणः द्वितीया इति उच्यते। तत्र दोषोद्भावनं क्रियते। अनन्तरं भूषणसारे ननु चैत्रो ग्रामं गच्छति इत्यत्र ग्रामस्येव चैत्रस्यापि क्रियाजन्यग्रामसंयोगरूपफलाश्रयत्वात् कर्मतापत्तौ चैत्रश्चैत्रं गच्छति इत्यापत्तिः। प्रयागतः काशीं गच्छति चैत्रे प्रयागं गच्छति इत्यापत्तिश्च। क्रियाजन्यसंयोगस्य काश्यामेव विभागस्य प्रयागेऽपि सत्त्वात् इति चेत् एवं पूर्वपक्षम् उक्त्वा तस्य निषेधः क्रियते नेति इति चेत् ननु चैत्रो ग्रामं गच्छति इत्यत्र ग्रामस्येव चैत्रस्यापि क्रियाजन्यग्रामसंयोगरूपफलाश्रयत्वात् कर्मतापत्तौ चैत्रश्चैत्रं गच्छति इत्यापत्तिः। प्रयागतः काशीं गच्छति चैत्रे प्रयागं गच्छति इत्यापत्तिश्च। क्रियाजन्यसंयोगस्य काश्यामिव विभागस्य प्रयागेऽपि सत्त्वात् इति चेत् न। इदानीं स्पष्टतया ज्ञातव्यमस्ति चैत्रः ग्रामं गच्छति। तत्र गमनव्यापारस्य फलं किम्? उत्तरदेशसंयोगः। ग्रामं गच्छेत् तर्हि ग्रामसंयोगः फलं भवति। चैत्रः कर्ता अस्ति, चैत्रः ग्रामं गच्छति। इदानीं चैत्रः यदा ग्रामं प्राप्नोति तदानीं फलं सञ्जायते। किं? संयोगः, चैत्रस्य ग्रामेण संयोगः। तादृशसंयोगः यथा ग्रामे वर्तते तथा चैत्रेपि वर्तते। यदि धात्वर्थफलाश्रयत्वं कर्म भवति तर्हि चैत्रेपि संयोगः अस्ति इति कारणेन चैत्रः अपि कर्म स्यात्। एवं तर्हि चैत्रः ग्रामं गच्छति इतिवत् चैत्रः चैत्रं गच्छति इत्यपि प्रयोगः आपद्येत इति पूर्वपक्षः। चैत्रः चैत्रं गच्छति। किं कारणं? चैत्रस्यापि उत्तरदेशेन संयोगः भवति। एवञ्च फलं तद् फलाश्रयः भवति चैत्रोऽपि ग्रामवत्। अतः ग्रामं गच्छति, ग्रामस्य कर्मत्वात् ग्राममिति द्वितीया भवति। तद्वत् चैत्रस्यापि कर्मत्वात् चैत्रम् इत्यपि स्यात्। एवं चैत्रः चैत्रं गच्छति इति प्रयोगापत्तिः इति सन्देहः इति पूर्वपक्षः। तद्वत् प्रयागतः काशीं गच्छति चैत्रे प्रयागं गच्छति इत्यापत्तिश्च। चैत्रः प्रयागात् काशीं गच्छति। तत्र गमनेन पूर्वदेशेन विभागः अपि सम्भवति। गमनस्य फलं भवति प्रयोगात् चैत्रस्य विभागः। यथा काश्या संयोगः भवति, परन्तु काश्या संयोगस्य साधनाय पूर्वदेशात् विभागः अपि सम्भवति। तादृशविभागः अपि गमनव्यापारस्य फलं भवति। अतः प्रयागात् इत्यस्य स्थाने प्रयागं गच्छति
क्रियाजन्यफलशालित्वात् क्रियाजन्यफलाश्रयत्वात् प्रयागः अपि कर्म भवति एवञ्च कर्मणि द्वितीया स्यात् एवं प्रयागं गच्छति इति प्रयोगः स्यात् इत्याशङ्का परन्तु तस्य निषेधः क्रियते एवं न भवति कस्मात् न भवति इति अत्र उच्यते ग्रामस्येव चैत्रस्यापि फलाश्रयत्वेपि तदीयकर्तृसंज्ञया कर्मसंज्ञायाः बाधेन चैत्रः चैत्रमिति प्रयोगासम्भवात् ग्रामस्य फलाश्रयत्वम् अस्ति ग्रामस्य फलाश्रयत्वं गमनेन साध्यं यत् फलं संयोगरूपं तस्य आश्रयः इति ग्रामः कर्म भवति फलाश्रयत्वं तत्र चैत्रस्य अपि अस्ति तादृशफलाश्रयत्वं किं तत्र संयोगः कर्तुः अपि भवति एवं तर्हि कर्मत्वं कस्मात् नास्ति इति प्रश्नः तत्र द्वितीयोत्पत्तौ संज्ञायाः एव नियामकत्वात् द्वितीयोत्पत्तौ संज्ञाया एव नियामकत्वम् अस्ति संज्ञाद्वारा एव द्वितीयावृत्तिः कर्मसंज्ञया द्वितीयावृत्तिः कर्मसंज्ञा केन सूत्रेण कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेण आकटारादेका संज्ञा इति अधिकारे कर्मसंज्ञा विधीयते एवं कर्मसंज्ञा अस्ति परन्तु कर्तृसंज्ञा अपि तस्मिन्नेव प्रकरणे भवति कर्मसंज्ञायाः परं कर्तृसंज्ञा विधीयते स्वतन्त्रः कर्ता एवञ्च क्रियानिष्पादने स्वतन्त्रः अत्र कर्ता भवति चैत्रः भवति इदानीं चैत्रस्य कर्तृसंज्ञा स्वतन्त्रकर्ता इति सूत्रेण पुनः फलाश्रयः कर्म भवति इति रीत्या फलं संयोगः अस्ति संयोगाश्रयः भवति चैत्रः इति कारणेन कर्मत्वं स्यात् इति पूर्वपक्षः परन्तु तत्र कर्मसंज्ञाविधायकं सूत्रमस्ति एवञ्च तत्सूत्रस्य परसूत्रम् एवञ्च एकमेव भविष्यति तत्र एकैव संज्ञा भविष्यति का संज्ञा भविष्यति पराया संज्ञा पराया का संज्ञा अस्ति कर्तृसंज्ञा एवञ्च चैत्रस्य कर्तृसंज्ञया कर्मसंज्ञायाः बाधः अतः द्वितीयोत्पत्तौ संज्ञा अपि संज्ञा एव नियामिका भवति अतः कर्मसंज्ञा नास्ति इति कारणेन चैत्रं गच्छति चैत्रः चैत्रं गच्छति इति प्रयोगः नास्ति एवं संज्ञा एव नियामिका इत्युक्तं तदेव अत्र उच्यते अन्यथा गमयति कृष्णं गोकुलम् इत्यत्रैव पाचयति कृष्णेन इत्यत्रापि कृष्णपदात् द्वितीयावृत्तेः कृष्णः गोकुलं गच्छति कश्चन कृष्णं गोकुलं गमयति तत्र कृष्णमिति द्वितीया कथं कृष्णस्य
निजन्ते यदि बुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मणाम् अनिकर्ता सणौ इति कर्मत्वप्राप्तिः प्रयोज्यव्यापारस्य गमनार्थकादीनां धातूनां प्रयोज्यकर्ता निजन्ते कर्म भवति इति कर्मसंज्ञा विधानमस्ति। तादृशकर्मसंज्ञा अस्ति इति कारणेन गमयति कृष्णं गोकुलमित्यत्र कृष्णशब्दात् द्वितीयः। कृष्णः गोकुलं गच्छति इति केवलक्रियाव्यवहारे प्रयोज्यक्रिया व्यापारे तत्र कृष्णः कर्ता भवति, परन्तु तस्यैव कृष्णस्य निजन्तस्थले शास्त्रेण कर्मत्वं विधीयते यदि बुद्धिप्रत्यवसानार्थ्यत्यादि सूत्रेण। परन्तु कृष्णः पचति, तम् अपरः प्रेरयति, पाचयति, तत्र कृष्णशब्दस्य किं रूपं स्यात्? द्वितीयान्तं वा तृतीयान्तं वा? तत्र कृष्णस्य कर्मत्वप्रापकं सूत्रं किमपि नास्ति, शास्त्रं नास्ति। अतः तत्र प्रयोज्यव्यापारस्य कर्ता भवति कृष्णः, परन्तु पाचयति इति निजन्तप्रयोगे तिङ्प्रत्ययेन कर्ता उच्यते, परन्तु सः कर्ता निजन्तप्रेरकव्यापारस्य कर्ता। अतः तद्बोधनाय तृतीयाविभक्तिः नैव आवश्यकी। केवलं तत्र प्रयोजकव्यापारस्य कर्तुः ज्ञानाय शब्दः प्रयोक्तव्यः, एवञ्च शब्दसाधुत्वमात्रार्थं प्रथमा। अन्यथा यदि पूर्वोक्तरीत्या वयं वदामः तर्हि कर्मत्वेन द्वितीयं स्यात्, परन्तु कर्मत्वं नास्ति। अत्र प्रयोज्यव्यापारस्य कर्ता एव भवति। सः कर्ता अनभिहितः। तत्र अनभिहिते कर्तरि तृतीय कर्तृकरणयोस्तृतीया इति सूत्रेण। अतः कृष्णेन पाचयति इत्येव प्रयोगः, न तु कृष्णपदात् द्वितीयावृत्तिः। अन्यथा केवलं फलाश्रयस्य कर्मत्वं स्वीक्रियते तर्हि एव तादृशदोषः कृष्णपदात् कृष्णेन पाचयति इत्यत्र द्वितीया प्रसक्तिः। सर्वत्र कर्मसंज्ञा एव नियामिका भवति। कर्मसंज्ञा अस्ति चेत् कर्म अनभिहितं तर्हि द्वितीया स्यात्। पुनः शाब्दबोधः चैत्रश्चैत्रमित्यत्र स्यात् इति दोषः उद्भाव्यते। चैत्रः चैत्रं गच्छति इति, तत्र अस्माकं किं समाधानं? चैत्रः धात्वर्थगमनक्रियाजन्य फलस्य संयोगस्यापि आशयः भवति इति कारणेन तस्य
कर्मत्वं स्वीकृत्य द्वितीया उच्यते तर्हि एवं चैत्रः चैत्रं गच्छति इति व्यवहारः क्रियते तर्हि ततः शाब्दबोधः स्यात् इति एकः पक्षः। तदनीय वयं वदामः भूषणसारे उच्यते तथा व्युत्पन्नानाम् इष्टापत्तेः। तादृशरीत्या व्युत्पन्नाः सन्ति तर्हि व्युत्पन्नाः व्युत्पत्तिः कार्यकारणभावः। व्युत्पत्तिं स्वीकृतवन्तः व्युत्पन्नाः। एवं तत्र फलाश्रयत्वरूपकर्मत्वं स्वीकृत्य द्वितीया भवति इति ये अङ्गीकुर्वन्ति तेषां शाब्दबोधः जायते तर्हि तत्र अस्माकं विरोधः नास्ति। शास्त्रानुसारेण वयं स्वीकुर्मः, वैयाकरणाः स्वीकुर्मः। अन्ये तु कदाचित् अन्यथा व्युत्पन्नाः सन्ति, तेषामपि शाब्दबोधः भवति। वैयाकरणानां तादृशशाब्दबोधः न भवति, लोकेपि तादृशप्रयोगः नास्ति। परन्तु केचित् तथा व्युत्पत्तिं स्वीकृत्य ततः बोधं स्वीकुर्वन्ति तर्हि अस्तु नाम इत्येव अस्माकं मतम्। अन्यथा उच्यतां वा प्रकारतासम्बन्धेन धात्वर्थफलविशेषकबोधं प्रति धात्वर्थव्यापार अनधिकरण आश्रयोपस्थितिर्हेतुरिति कार्यकारणभावान्तरम्। अन्यथा कार्यकारणभावस्य अन्यस्य कल्पना उचितं। कथं? धात्वर्थफलविशेषकशब्दबोधः आवश्यकं तर्हि तत्र प्रकारतया भानं तस्य कस्य धात्वर्थव्यापार अनधिकरण आश्रयोपस्थितिः हेतुः। प्रकृते चैत्रस्य व्यापार अनधिकरणत्वाभावात् न बोधः। व्यापार अनधिकरणत्व एवञ्च अभावात्। चैत्रः व्यापार अधिकरणं भवति, न तु व्यापार अनधिकरणम्। एवञ्च फलमस्ति, एवञ्च फलस्य यदधिकरणं भवति ततः भिन्नाधिकरणं भवति। एवञ्च तत्र तादृश अधिकरणत्वं धात्वर्थव्यापार व्यापार अनधिकरण आश्रयोपस्थितिः तत्र नास्ति इति तत्र दोषो नास्ति। पुनः उच्यते प्रयागस्य कर्मत्वं तु संभावितमपि न। एवं प्रयागस्य कर्मत्वं कुत्र? प्रयागात् काशीं गच्छति, प्रयागतः काशीं गच्छति इति प्रयोगस्य स्थाने प्रयागं गच्छति इत्यपि स्यात् इति आपत्तिः पूर्वम् उक्ता। तस्य दोषस्य परिहारः कथम् उच्यते? प्रयागस्य कर्मत्वं न सम्भावितं। किं कारणं? धात्वर्थस्य फलस्य आश्रयः कर्म। गच्छति इत्यस्य उत्तरदेशसंयोगः फलं भवति, न तु विभागः फलं। पूर्वदेशविभागः फलं नास्ति, धात्वर्थफलं नास्ति। तस्य उत्तरदेशसंयोगार्थं व्यापारे कृते
पूर्वदेशेन विभागः सम्भवति इति तु सत्यं, परन्तु स विभागः धात्वर्थफलं न, धात्वर्थफलस्य आश्रयः एव कर्म भवति। अतः प्रयागस्य कर्मत्वं न सम्भाव्यते। समभिव्याहृत धात्वर्थफलशालित्वस्यैव क्रियाजन्येत्यनेन विवक्षणस्य उक्तप्रायत्वात्। क्रियाजन्यफलशालित्वं कर्मत्वं, क्रियाजन्यफलाशयत्वं कर्मत्वम् इत्युक्तम्। समभिव्याहृत धातुः तस्येह अर्थः फलं नाम तस्य फलस्य आश्रयः कर्म। अत्र प्रयागतः काशीं गच्छति इति वाक्ये समभिव्याहृत धातुः गमुधातुः, गमुधातोः अर्थः व्यापारः अस्ति। पादादीनाम् उत्क्षेपणावक्षेपणादि तेन व्यापारेण जन्यं फलं काशीसंयोगः। उत्तरदेशः काशी, काशीसंयोगः, काश्य चैत्रस्य संयोगः। तादृशफलस्य संयोगस्य आश्रयस्यैव कर्मत्वेन विवक्षा। विभागस्य तादृशधात्वर्थत्वं नास्ति इति कृत्वा कर्मत्वं न सम्भवति इति तत्र आशयः। अत्र नैयायिकाः कथम् एतं दोषं निवारयति? नैयायिकास्तु आद्यदोषवारणाय परसमवेदत्वं, द्वितीयदोषवारणाय धात्वर्थतावच्छेदकत्वं फले विशेषणं द्वितीयावाच्यम् इत्युपाददते। परसमवेदत्वं धात्वर्थक्रियायाम् अन्वेति। एवञ्च तथैव कार्यकारणभावान्तरकल्पनात्। तत्र कार्यकारणभावः व्युत्पत्तिः कल्प्यते अन्यथा। तत्र किं परसमवेदत्वं धात्वर्थक्रियायाः, धात्वर्थक्रियायां परसमवेदत्वम् अन्वेति। एवञ्च परसमवेदत्वमपि ते स्वीकुर्वन्ति नैयायिकाः। एवं धात्वर्थफलमस्ति, धात्वर्थफल आश्रयः, फलाश्रयः अस्ति। काशीं गच्छति इत्यत्र काशी वा, तत्र पुनः तद्भिन्नसमवेदत्वं व्यापारस्य अस्ति। धात्वर्थफलस्य आश्रयः यद्फलं तस्य आश्रयात् काश्याः भिन्नं वस्तु परं तस्मिन् समवेतः व्यापारः, तस्मिन् समवेतः व्यापारः। एवञ्च तत् तादृश एव तत्र इदानीं पूर्वोक्तरीत्या परिहारः कृतः। अत्र तथैव कार्यकारणभावान्तरकल्पनात् परत्वमपि द्वितीयया स्वप्रकृत्या अपेक्षया बोध्यते। तथा च चैत्रस्तण्डुलं पचति इत्यादौ
തണ്ടുല അന്യസംവേദ വ്യാപാരജന്യ ധാത്വർത്ഥതാവച്ഛേദക വിക്ലിത്തിശാലിത്വാത് തണ്ടുലാനാം കർമ്മത. തണ്ടുലസ്യ തണ്ടുലഭിന്നാത് തണ്ടുലഭിന്നേ സംവേദഃ. തണ്ടുലഭിന്നേ ഇത്യുക്തെ തണ്ടുലഭിന്നേ ചൈത്രേ സമവേദഃ വ്യാപാരः തജ്ജന്യ ധാത്വർത്ഥതാവച്ഛേദക വിക്ലിത്തി ശാലിത്വം വിക്ലിത്തി ആശയത്വം തണ്ടുലാനം. എവഞ്ച അന്യസമവേദഃ അപി വ്യാപാരः ഭവതി തർഹി തത്ര താദൃശസ്യ കർമ്മത്വം ഭവതി കർമ്മതാ ഭവതി തണ്ടുലാനാം കർമ്മത. ശാബ്ദബോധസ്തു തണ്ടുല സമവേദ ധാത്വർത്ഥതാവച്ഛേദക വിക്ലിത്യനുകൂല തണ്ടുല അന്യസംവേദ ക്രിയാജനക കൃത്രിമം ചൈത്രഃ ഇത്യാഹു. നൈകായികരീത്യ ശബ്ദബോധ ഉച്യത്തെ തണ്ടുല സമവേദ ധാത്വർത്ഥതാ അവച്ഛേദക വിക്ലിതിഃ. തണ്ടുല സമവേദ ധാത്വർത്ഥഃ ഭവതി വിക്ലിതിഃ. തദനുകൂല വ്യാപാരः തദനുകൂല കൃതിः തദനുകൂല കൃതിः अस्ति. തണ്ടുല അന്യസമവേദ ക്രിയ अस्ति. താദൃശ കൃതിമാൻ ചൈത്രः. വിക്ലിത്യനുകൂലः വ്യാപാരः തണ്ടുല അന്യസമവേദ സംവേദः താദൃശ വ്യാപാരജനക കൃതിമാശ്ചൈത്രः. കൃതിമാൻ ഇതി കഥനം നൈയായികാനാം മത്തെ തിങ്ങർത്ഥः കൃതിः अस्ति. വ്യാപാരः ധാത്വർത്ഥः ഭവതി. വ്യാപാരജനികാ കൃതിः अस्ति. തത്ര തണ്ടുലേ സംവേദः ധാത്വർത്ഥः വിക്ലിത്തിः ഭവതി. ധാത്വർത്ഥരൂപ വ്യാപാരः अपि अस्ति. തണ്ടുലസംവേദ വിക്ലിത്തി അനുകൂല വ്യാപാരः अस्ति. തത് കുത്ര വർത്തത്തെ തണ്ടുലാത് അന്യസ്മിൻ സമവേദ വ്യാപാരः ഭവതി. താദൃശ ക്രിയാജനക കൃതിമാൻ ചൈത്രः. एवञ्च तण्डुल इदानीं द्वितीयायाः प्रकृतिः प्रातिपदिकं तस्मिन् फलं विक्लितिः भवति. एवञ्च तादृशविक्लितजनकव्यापारः भवति. सः व्यापारः परस्मिन् वर्तते, चैत्रे वर्तते. एवञ्च तादृशक्रियाजनककृतिः कुत्र कस्य चैत्रस्य एवं शब्दबोधः इति वदन्ति. इदानीं नैयायिकानाम् एतत् मतं भूषणसारकारस्य इष्टं. नैयायिकमतं भूषणसारकाराय भट्टोजिदीक्षिताय कौण्डभट्टाय भूषणसारकाराय कौण्डभट्टाय न रोचते. स वदति तद् न रोचयामहे, तद् तत्र अस्माकं रुचिः नास्ति, अथवा तद् अस्मभ्यं न रोचते. परसमवेदत्वादेः गौरवेण वाच्यत्वात्. परसमवेदत्वं भवति तर्हि तत्र गौरवं भवति, अधिकतया वक्तव्यमिति. अतिप्रसङ्गः किं द्वितीयायाः शाब्दबोधस्य वा.
अत्र अतिप्रसङ्गः स्यादित्युक्ते अतिप्रसङ्गः कुत्र भवति? द्वितीयायाः अतिप्रसङ्गः भवति वा अथवा शाब्दबोधस्य अतिप्रसङ्गः वा? नाद्यः तावत् वाच्यकथनेपि तत्तादव स्यात्। इदानीं परसमवायत्वं स्वीक्रियते तर्ह्यपि दोषस्य तादवस्थ्यमस्ति। गमेति कृष्णं गोकुलम् इतिवत् पाचेति कृष्णं गोपः इत्यापत्तेः पूर्वोक्तरीत्या विक्लित्यनुकूल तण्डुल अन्यसमवेत अग्निसंयोगरूप धात्वर्थाश्रयत्वात्। इदानीं तण्डुलं पचति इत्यत्र अस्ति चैत्रः। पुनः तण्डुलं पच्यते स्वयमेव इत्यपि आपत्तिः स्यादिति वदन्ति। कर्तृकर्मणि प्रयोगः भवेत्। तत्र कर्तृकर्मणि प्रयोगे कर्तृकर्मणि न कर्मकर्तरि प्रयोगे कर्मकर्ता भवति। एवं तर्हि तण्डुलं पच्यते स्वयमेव, तण्डुलः पच्यते स्वयमेव इति सार्वत्रिकः प्रयोगः, साधुप्रयोगः। परन्तु तण्डुलं पच्यते स्वयमेव इत्यापत्तिः। किं कारणं? विक्लित्यनुकूल तण्डुल अन्यसमवेत अग्निसंयोगरूप धात्वर्थाश्रयात्। विक्लित्यनुकूल तण्डुलः अस्ति, ततः अन्यस्मिन् समवेतः अग्निसंयोगः अस्ति। तादृश अग्निसंयोगरूप धात्वर्थः अस्ति इति कारणेन पचनक्रिया तर्हि तत्र तण्डुलस्य कर्मत्वापत्तिः परसमवेतत्वे कर्मत्वापत्तिः भवति। व्यापारस्य तण्डुलाश्रये भिन्ने अधिकरणे वर्तमानत्वे सति तण्डुलस्य कर्मत्वं स्यात् द्वितीया स्यात् इति आक्षेपः। शाब्दबोध अतिप्रसङ्गोऽपि उक्तरीत्यैव निरस्तः। शाब्दबोध अतिप्रसङ्गः अपि पूर्वोक्तरीत्या निरस्यते। परसमवेदत्वस्य शक्यत्वेपि परत्वस्य परसमवेदत्वस्य च इष्टान्वयलाभाय अनेकशः कार्यकारणभाव अभ्युपगमे गौरवतरत्वम् इति स्पष्टं भूषणे बृहद्भूषणे स्पष्टतया प्रतिपाद्यते। एवं परसमवेदत्वम् अपि शक्यत्वम् इति स्वीक्रियते तर्हि परसमवेदत्वमपि स्वीकृत्य शक्यत्वं प्रतिपाद्यते तर्हि परत्वस्य परसमवेदत्वस्य च इष्टान्वयलाभाय कार्यकारणभावे विविधरीत्या योजनीयः इति बहुविधकार्यकारणभावः कल्पनीयः इति गौरवमस्ति। तादृशगौरवम् अतिमहत् एवञ्च गौरवतरत्वात् इति भूषणे बृहद्भूषणे स्पष्टतया प्रतिपादितम्। एवं कर्मत्वं प्रतिपादितं। कर्तृक्रिया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। एवञ्च कर्मणि द्वितीया इत्यप्युक्तम्। तत्र कर्मत्वस्य अतिप्रसङ्गमपि वादितम्।
തദനന്തരം കർമ്മണഃ സപ്തവിധത്വം അത്ര പ്രതിപാദയിതും ഉദ്യുക്തേ ഭൂഷണസാരകാരः. ഭൂഷണസാരേ ഉച്യത്തെ ഏതച്ച സപ്തവിധം. അനന്തരം കാരിക വാക്യപദീയകാരികാः സന്തി. നിർവർത്യഞ്ച വികാര്യഞ്ച പ്രാപ്യം ചേതി ത്രിധാ മതം തച്ച ഈപ്സിതതമം കർമ്മ ചതുർത്ഥ അന്യത്തു കൽപ്പിതം. ഔദാസീന്യേന യത് പ്രാപ്യം യച്ച കർത്തുരനീപ്സിതം സപ്ജ്ഞാന്തരൈഃ അനാഖ്യാതം യദ്യച്ചാപ്യന്യപൂർവകം ഇതി. വാക്യപദീയാത് നിർവർത്യഞ്ച വികാര്യഞ്ച പ്രാപ്യം ചേതി ത്രിധാ മതം തച്ച ഈപ്സിതതമം കർമ്മ. ഈപ്സിതതമം കർമ്മ ത്രിധാ നിർവർത്യം വികാര്യം പ്രാപ്യഞ്ച. അന്യത് ഈപ്സിതമം കർത്തൃസമം കർമ്മ ഇതരഃ പരം തഥായുക്തം ച അനീപ്സിതം ഇത്യാദിഭിः അപി കർമ്മത്വം വിധീയത്തെ. കർമ്മസംജ്ഞാ വിധീയത്തെ. താദൃശ കർമ്മ അന്യത് കർമ്മ. അന്യത് കർമ്മ ചതുർത്ഥ കൽപ്പിതം. തത്ര സ്പഷ്ടതയാ പ്രതിപാദനം ആഗമിഷ്യതി. അനീപ്സിതതമം അപി ഭവതി. തത്ര ഈപ്സിതമം കർത്തുരീപ്സിതമം കർമ്മ ഇതി സൂത്രവിഹിതം. തത്ത് കർമ്മ നിർവർത്യം വികാര്യം പ്രാപ്യമിതി ത്രിധാ. അന്യത് സൂത്രാന്തനിർദ്ദിഷ്ടം ചതുർധ. തത് ഔദാസീന്യേന പ്രാപ്യം. പുനഃ കിം തത് ഔദാസീന്യേന അപി അസ്തി. താടസ്ഥ്യേന പ്രാപ്യമസ്തി. പുനഃ ചോരവിഷാദി ദുഷ്ടമപി അസ്തി. एवं चोरस्य तद्विषस्य अपि विषं भुङ्क्ते इत्यत्र विषस्य द्वेष्यकर्मत्वमस्ति. अनीप्सितं कर्म भवति. तत्र ताडस्थ्यमत्र अस्ति. ग्रामगमनावसरे तृणस्य स्पर्शः. द्वेष्यकर्म भवति विषभोजनं. तत्तु चोरदर्शनम्. एतद्द्वयम् अर्थात् ताटस्थ्यात् प्राप्यं कर्म, उदासीनं कर्म, तद्वत् द्वेष्यं कर्म इति द्वयमपि तथायुक्तं च अनीप्सितमिति सूत्रेण निर्दिष्टम्. पुनः अकथितं च इति सूत्रेण अपादानादिविशेषैः अविवक्षितस्य कारकस्य कर्मसंज्ञा विधीयते. एवञ्च संज्ञान्तरैः अनाख्यातम् अपादानादि संज्ञाभिः अनाख्यातम् अकथितं तस्यापि
കർമ്മത്വമുക്തം. അവിവക്ഷിത കർമ്മ അകഥ്യം ചേതി സൂത്രനിർദ്ദിഷ്ടം. പുനഃ യച്ചാപി അന്യപൂർവകം അന്യത് കാരകം പൂർവം വിശ്രുതത് യഥാ ദേവദത്തം അഭികുത്യതി ഇത്യത്ര ദേവദത്താദികം ദേവദത്തം അഭികൃത്യതി പരന്തു ദേവദത്തായ കൃത്യതി ഇത്യത്ര ബൃഹദ്ഗൃഹേഷ്യാർത്ഥാനാം യം പ്രതി കോപഃ ഇതി സൂത്രേണ സമ്പ്രദാനസഞ്ജ്ഞാ അസ്തി. പരന്തു ഉപസർഗः अस्ति तर्हि उपसर्गः तत्र दृहादिभ्यः तादृभ्यः पूर्वं भवति तर्हि तत्र सम्प्रदानं कृतगृहेष्यार्थानां सूत्रेण विहितं सम्प्रदानं तत्र कर्म भवति. कृतद्रुहोपसृष्टयोः कर्म इति. एवं अन्यपूर्वकं भवति यत्र अन्यपूर्वकं नाम उपसर्गादिपूर्वकं धातो प्रयोगे तत्र अन्यकारकस्य सम्प्रदानकारकस्य अत्र कर्मसंज्ञा विधीयते. एवं कर्म इदानीं चतुर्था अत्र उक्तं. प्रथमं निर्वर्त्यं विकार्यं प्राप्यमिति त्रिधा उक्तं. तदनन्तरम् औदासीन्येन प्राप्यं अनीप्सितं द्वितीयं सप्ञान्तरैः अपादानादि विशेषैः अविवक्षितं तृतीयं ततः अन्यपूर्वकं चतुर्थं. सर्वमपि संयोज्य वयं पश्यामः तर्हि कर्म सप्तविधं निर्वर्त्यञ्च विकार्यञ्च प्राप्यञ्च चेदि त्रिधामतं तच्च ईप्सितमं कर्म. अन्यत् अनीप्सितं कर्म उदासीनमप्यस्ति अनीप्सितमप्यस्ति अपादानादि संज्ञाभिः अविवक्षितम् अपि अस्ति. पुनः अन्यपूर्वकमपि अस्ति. यदसज्जायते सद्वा जन्मना यत् प्रकाशते तन्निर्वर्त्यं विकार्यं तु द्वेधा कर्म व्यवस्थितं. कर्मणः त्रिविधत्वे प्रथमं द्विविधत्वमुच्यते. निर्वर्त्यं विकार्यम् इति. यदसज्जायते सद्वा जन्मना यत् प्रकाशते तन्निर्वर्त्यं विकार्यं तु द्वेधा कर्म व्यवस्थितं. प्रकृत्युच्छेदसम्भूतं किञ्चित् काष्ठादिभस्मवत् किञ्चित् गुणान्तरोत्पत्त्या सुवर्णादिविकारवत्. क्रियाकृतविशेषाणां सिद्धिर्यत्र न गम्यते
ദർശനാദനുമാനാദ്വാ തത് പ്രാപ്യമിതി കഥ്യത്തെ ഇതി ച തത്രൈവ ഉക്തം. തത്ര വാക്യപതി ഏവ ഉക്തം നിർവർത്യവികാരിയോः ലക്ഷണം പ്രഥമം തദനന്തരം പ്രാപ്യസ്യ ലക്ഷണം ഉച്യത്തെ. തത്ര സതീവ അവിദ്യമാനാ വാ പ്രകൃതിഃ പരിണാമിനി യസ്യ നാശ്രിയത്തെ തസ്യ നിർവർത്യത്വം പ്രചക്ഷത്തെ ഇത്യപി വാക്യപദീയേ. സതീവ അവിദ്യമാനാ വാ പ്രകൃതിഃ പരിണാമിനി യസ്യ നാശ്രിയത്തെ തസ്യ നിർവർത്യത്വം. നിർവർത്യം ഇതി എവൻ്റെ ക്രിയയാ നൂതനതയാ സാധനീയം. സദൈവ അന്യഥാ പരിണമത ഇതി നാസ്തി. താദൃശ പൂർവം സതീവ അവിദ്യമാനാ വാ പ്രകൃതിഃ പരിണമത്തെ ഇതി ന ആശ്രയത്തെ തർഹി തത്ര നിർവർത്യത്വം ഉച്യത്തെ. വസ്തു നൂതനതയാ ഉത്പദ്യത്തെ. കഥമസ്തി? പ്രകൃത്യുച്ഛേദസംഭൂതം. പ്രകൃതി ഉദാഹരണം തത്ര മൃത് പ്രകൃതി ഘടസ്യ എവഞ്ച പ്രകൃത്യുച്ഛേദസംഭൂതം तत्र किञ्चित् काष्ठादिभस्मवद् अपि अस्ति. तत्र प्रकृतेः उच्छेदेन सम्भवति खडः सम्भवति. खडः निर्वर्त्यः. एवञ्च कृञ्धातोः सम्बन्धेन धात्वर्थसम्बन्धेन वयं निर्वर्त्यत्वं विकारित्वं च वदामः. एवञ्च खडः पूर्वं नास्ति. एवञ्च पूर्वरूपम् अपि नाशयित्वा खडस्य निर्माणं करोति कश्चित्. एवञ्च प्रकृतिविषये विवक्षा नास्ति. तर्हि नूतनरूपेण वस्तु निर्मीयते. तर्हि तत्र प्रकृतेः उच्छेदः अस्ति इति भावनया वयं वदामः. तत्कर्म निर्वर्त्यं कर्म. एवञ्च कृञ्धातोः अर्थस्य करणस्य कर्मत्वेन यः घटः अस्ति सः घटः निर्वर्त्यः. पुनः काष्ठं दहति, अग्निना दहति, तदानीं भस्म सञ्जायते. अनि काष्ठस्य नाशेन प्रकृतेः उच्छेदेन काष्ठं भस्म भवति. एवञ्च भस्म अपि निर्वर्त्यं भवति. परन्तु इदानीम् अस्ति वस्तु तत्र केवलं गुणान्तरस्य उत्पत्तिः एव क्रियते. यथा सुवर्णं भवति, सुवर्णस्य गुणादिविकारेण कुण्डलादिनिर्माणं भवति. तदानीं विकारः क्रियते सुवर्णस्य. तत्र विकार्यं कर्म इति वयं वदामः. सुवर्णेन अन्यत् किमपि निर्मीयते तर्हि सुवर्णं तत्र विकार्यं कर्म भवति. पुनः अपरं कर्म अस्ति प्राप्यं कर्म.
പ്രാപ്യം കർമ്മ കിം ഭവതി വാക്യപദീയ ഉച്യത്തെ ക്രിയാകൃതവിശേഷാണാം സിദ്ധിഃ യത്ര ന ഗമ്യത്തെ ദർശനാത് അനുമാനാദ്വാ തത് പ്രാപ്യമിതി കഥ്യത്തെ. ക്രിയയാ വിശേഷഃ നിർമീയത്തെ, താദൃശവിശേഷः നിർവർത്തിയെ കർമ്മണി अपि ദൃശ്യത്തെ, വികാര്യെ കർമ്മണി अपि ദൃശ്യത്തെ. ക്രിയാകൃതവിശേഷസ്യ സിദ്ധിഃ യത്ര ഭവതി, യത്ര കാര്യേ ഭവതി തത്ര തത് കാര്യം നിർവർത്തിയം വാ വികാര്യം വാ. പരന്തു യത്ര ന ഗമ്യത്തെ ദർശനാദ് അനുമാനാദ്വാ തത് പ്രാപ്യം ഇത്യുച്യത്തെ. കശ്ചന ഘടം ദൃഷ്ടവാൻ തത് ഘടം പശ്യതി ഇതി വ്യവഹാരः. ദർശനക്രിയായാः കർമ്മ ഘടः. एवं दर्शनेन घटे विशेषः कोऽपि न क्रियते. क्रियाकृतविशेषाणां सिद्धिः उपलब्धिः नास्ति. दर्शनाद्वा दृष्टुं न ज्ञातुं शक्यते केनापि अयं घटः दृष्टो वा न वा. അനുമാനമപി കർത്തും ന ശക്യത്തെ. ദർശനക്രിയാസംബന്ധേന അയം ഘടഃ കേനാപി ദൃഷ്ടോ വാ ന വാ ഇതി ജ്ഞാതും ന ശക്യത്തെ. അനുമാനേന അന്യത് കിമപി ജ്ഞാതും ശക്യത്തെ. തത്ര വികാരः കൃതः തർഹി ജ്ഞാതും ശക്യത്തെ. തത്ര ദർശനേന കഥാചിത് അനുമാനേന. परन्तु दर्शनक्रियापेक्षया एकस्मिन् वस्तुनि विशेषः जायते वा न वा इति वयं न जानीमः. दर्शनक्रिया विशेषः नैव क्रियते वस्तुनि. एवञ्च दर्शनक्रियापेक्षया कर्मणः प्राप्यत्वम्. भूषणसारे उच्यते च तत्रैव उक्तं घटं करोति इत्याद्यम् इत्युक्तम् उच्छेदेन. पुनः काष्ठं भस्म करोति, सुवर्णं कुण्डलं करोति इति च द्वितीयमिति. तत्र पूर्वं मया उक्तं भस्म करोति इति काष्ठं, काष्ठस्य उच्छेदः भवति इति कृत्वा भस्मः जायते इति. परन्तु मतान्तरेण अत्र उच्यते काष्ठस्यैव विकारः भस्म इति. तर्हि तत्र भस्म विकार्यं कर्म भवति. तत्र भस्म विकार्यं कर्म. सुवर्णं कुण्डलं करोति इत्यपि विकार्यं कर्म. घटं पश्यति इति तृतीयं प्राप्यं कर्म. पुनः तृणं स्पृशति इति उदासीनं कर्म. तृणं स्पृशति अर्थात् तत्र तृणस्य स्पर्शने इच्छा नास्ति कर्तुः. कर्तुः क्रिया प्राप्तुम् इष्टं नास्ति. परन्तु तत्र द्वेषः नास्ति. कश्चन ग्रामं गच्छति, गमनवेलायां गमनावसरे तृणं स्पृशति. एवञ्च तृणस्पर्शने कर्तुः द्वेषो नास्ति. अतः उदासीनं कर्म स्पर्शनस्य तृणमत्र. विषं भुङ्क्ते
एवञ्च विषस्य भोजने इच्छा नास्ति, कदाचित् अन्येन निर्बन्धेन विषं भुज्यति, तस्मिन् अवसरे यः भुङ्क्ते तस्य विषं द्वेष्यं भवति। एवञ्च द्वेष्यं कर्म तद् उदासीनं कर्म द्वेष्यं कर्म च अनीप्सितं भवति। अनीप्सितं कर्म। पुनः दोग्धि गां दोग्धि इति सप्नान्तरैः अनाख्यातम् अकथितं। गां दोग्धि पयः दोहनकर्मणा प्राप्तुम् इष्टतमं पयः भवति, परन्तु पयः गोः अपादानात् प्राप्यते। परन्तु गोः अपादानत्व विवक्षा नास्ति चेत् अकथितञ्च इति सूत्रेण गोः कर्मत्वं तत्र विधीयते। एवं सप्नान्तरैः अनाख्यातम् अपादानादि सप्नान्तरैः अनाख्यातं कर्म अस्ति। उदाहरणं गां दोग्धिपयः इत्यत्र गोः कर्मत्वम्, अत एव गाम् इति तत्र कर्मत्वेन कर्मणि द्वितीया। तत्र केषां धातूनाम् अकथितम् अविवक्षितं कारकं कर्म भवति इति दुह्यादित्यादि वार्तिकोक्तकारिकाभिः उक्तमस्ति। तद् पठनीयमस्ति। पुनः अन्यपूर्वकम् इत्यस्य उदाहरणं भवति क्रूरम् अभिकृत्यति। क्रूरम् अभिकृत्यति। क्रूरस्य विषये कृतद्रुहेष्यार्थानां यं प्रति कोपः इति सम्प्रदानत्वम्। क्रूरं प्रति अस्माकं क्रोधः एवं तर्हि क्रूराय क्रुध्यति। परन्तु अभि इति उपसर्गयोगी सम्प्रदानं कर्मसंज्ञकं भवति। अतः द्वितीया क्रूरम् अभिकृत्यति। अतः तत्र क्रूरस्य कर्मत्वम् अन्यपूर्वकत्वात्। अन्यपूर्वकं कर्म अपि भवति। एवं कर्मणां सप्तविधत्वम् अत्र उक्तम्। एतावत्पर्यन्तं द्वितीयायाः कर्म अर्थः। पुनः कर्मभेदाः उक्ताः। कर्मत्व व्यवहारे सति यत्र अधिप्रसङ्गः भवति तस्य अतिप्रसङ्गविषये अपि उक्तमस्ति। अस्तु।